तस्ततो योधा तद्रूपाधत्पराक्रमाः यावन्तपदिदास्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषा जातास्तद्वीर्यबलविक्रमाः तेजाभियुस्तत्र पुरुषा रक्तसम्भवाः समं मात्रभिरत्युग्रशस्त्रपादादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा भवाह रक्तं पुरुषास्ततो जाताः सहस्रजः वैष्णवे समरे जैनञ्चक्रेणाभिजगानः गदया ताडयामास इन्द्रियमसुरेश्वरम् वैष्णवे चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघान कौमारी वाराही च तदासना माहेश्वरी त्रिशूलेन रक्तबीजं महासुरम् सर्वा एवाहनत्प्रजग मातृ कोपदमाविष्टो रक्तबीजो महासुरः शक्तिशूलादिभिर्भुवे पपादयो वै रक्तौघस्तेना संशतजोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरैः सकलं जगद व्याप्तमासीत् ततो देवा भयमाजमुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राहतत्परम् उवाचकालीं चामुण्डे विस्तीर्णं वदनं कुरु मच्छस्त्रपादसम्भूतान् रक्तबिन्दून् महासुरान् रक्तबिन्दो प्रतीच्छत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चरणहेतुत्पन्नान् महासुरान् एवमेष क्षयन्दैत्यः क्षीणरक्तो गमिष्यति भक्षमाणास्तु याचो व्रानजोत्पत्स्यन्ति चापरे इत्युक्त्वा तान् ततो देवी शूलेनाभिजगानतम् मुखेन काली गृहे रक्तबीजस्य शोणितम् ततो सा वाजघानाथ गदया तत्र चण्डिकाम् न दास्यावेदनाञ्चक्रे गदापादोल्पिकामपि तस्याहदस्य देहात् बहुषु श्रावशोणितम् यतस्ततस्तद्वक्त्रेण चामुण्डा सम्प्रतीच्छति मुखे समुद्गताये स्या रक्तपातान् महासुराः खादात चामुण्डा पपोतस्य सुशोणितम् देवी शूलेन वज्रेण बाणैरतिभिर्टिभिः जात रक्तबीजं दञ्चामुण्डा पीतशोणितम् सपपातमही पृष्ठे शस्त्रसङ्घसमाहतः नीरक्तश्च महीपाल रक्तबीजो महासुरः ततस्ते हर्षमधुरमुवापुस्त्रिदशा नृप तेषां मातृगणो जातो नर्दा शृङ्मदोद्धतः स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये अष्टमः जगदम्बार्पणमस्तु ओं राजोवाच विचित्रमिदमाख्यानं भगवन् भवदा मम देव्याश्रितमाहात्म्यं रक्तबीजवदाश्रितम् भूयश्चेच्छाम्यहं श्रोतुं रक्तबीजे निपारदे चकार शुम्भो यत्कर्मनिशुम्भश्चादिगोपनः ऋषुर्वाच चकार गोपं सुतं रक्तबीजे निपारदे शुम्भासुरो निशुम्भश्च हतेष्वन्येषु जाहवे हन्यमानं महासैन्यं विलोक्यामर्जमुद्वहन् अभ्यधावन्निशुम्भोत मुख्यया सुरसेनया तस्याकृततदा वृक्षे पार्श्वयो च महासुराः सन्दष्टौष्टपुठा क्रुद्धा हन्तुं देवीमुपाजियुः आजगाम महावीर्यः शुम्भो विश्वबलैर्वृतः निहन्तुञ्जण्डिकाङ्गोपात् कृत्वा युद्धन्तु मातृभिः ततो युद्धमतीवासी देव्या शुम्भनिशुम्भयोः शरवर्णमतीवो ग्रम्मेघयोरिव वर्षतोः चिच्छेदान्ताञ्चलांस्ताभ्यां चण्डिका स्वचरोत्करैः ताडयामास जाङ्गेषु शत्रौ वैरसुरेश्वरौ निशुम्भो निशिलङ्खड्गं जन्मचादाय सुप्रभम् अताडयन्मूर्तिसिं वन्देव्या वाहनमुत्तमम् ताडिदेवाहने देवी क्षुरप्रेणासिमुत्तमम् निशुम्भस्याशुचिच्छेद जन्मजाप्यष्टचन्द्रकम् छिन्ने जर्मणि खड्गे जशक्तिं जिक्षेपसोदरः तामभ्यस्यद्विधा चक्रे चक्रेणाभिमुखागताम् कोपात्मादो निशुम्भोत शूलं जग्राहदानवः आयान्तं मुष्टिपातेन देवी तच्चाप्यचूर्णयत् आविद्यादगदां सोऽपि जिक्षेप चण्डिकां प्रति सापि देव्या त्रिशूलेन भिन्ना भस्मत्वमागता ततः परज्वस्तन्तमायान्तं दैत्यपुङ्गवम् आहत्य देवी बाणौघैरपातयत भूतले तस्मिन्न्यपतिते भूमौ निशुम्भे भीमविक्रमे भ्रातरयदेव संकृत्य प्रययौ हन्तुमम्बिकाम् शरथस्तस्तदाद्युज्जैर्गृहीत परमायुधैः भुजैरट्टाभिरुदुरैर्व्याप्याजैरं बभौ नमः तमायान्तौ समालोक्य देवी शङ्खमवादयत् ज्याशब्दं चापि धनुषश्चकारादेव दुःसहम् पूरयामास कुकुभोनिजगण्डास्वरेण च समस्तदैत्यसैन्यानां तेजोवधविदायिना ततस्सिंहो महानादैस्त्याजिदेव महामदैः पूरयामास गगनं गां तथैव दिशो दिशा ततः कालीदमुत्पद्य गगनं क्ष्मामदाडयत् कराभ्यान्तन्निनादेन प्राक्स्वनास्त्यजुरोहिताः अट्टाट्टहासमशिवं शिवदूतीचकारः तैः शब्दैरसुरास्त्रे सुशुम्भः कोपम्बरय्ययौ दुरात्मौ सृष्टति जय दिव्याजहाराम्बिकायुधा तदा जयेत्यभीतं देवैराकारिदंसितैः शुम्भेनागितया मुक्तिर्दालातिभीषणा आयान्तीवन्यगूढाभासा निरस्तामोल्कया सिंहनादेन शुम्भस्य व्याप्तं लोकत्रयान्तरम्
निर्घातनिस्वनो घोरोजितवानवनीपते शुम्भमुक्ताञ्छरान् देवी शुम्भस्तत्प्रहिताञ्छरान् चिच्छेदस्वशरैरुग्रैः शतजो ददात्रजः ततः सा चण्डिका क्रुद्धा शूलेनाभिजगानदम् शरदाभियतो भूमौ मूर्छितो निपपातः ततो निशुम्भः सम्प्राप्य चेतनामात्तकार्मुकः आजघानशरैर्देवीङ्गालीङ्गे शरणन्दथा पुरश्चकत्वा बाहूनामयुधं धनुदेश्वरः चक्रायुधे तृतीयश्चादयामास चण्डिकाम् ततो भगवती क्रुद्धा दुर्गा दुर्गार्दिनाशिनी चिच्छेदेवी चक्राणि स्वशरैः सायकां जदान् ततो निशुम्भो वेगेन गदामादाय चण्डिकाम् अभ्यधावत वयं द्वन्द्वैत्यसैन्यसमावृतः तस्या परत एवाशुगदाञ्चिच्छेद चण्डिका खड्गेन सितधारेण दशशूलं समाददे शूलहस्तं समायान्तन्निशुम्भममरार्दनम् हृदिविव्याधशूलेन वेगाविद्येन चण्डिका भिन्नस्य तस्य शूलेन हृदयान्निसृतोपरः महावीरस्तिष्ठेति पुरुषोऽवदन् तस्य निष्ठामतो देवी प्रहस्य स्वनवत्ततः शिरश्चिच्छेद खड्गेन ततो तावपतद्भुवि ततः सिंहस्य खादोग्रदौटाक्षुण्णशिरोधरान् असुरांसामृताकाली शिवदूतीरदापरान् भौमानी शक्तिनिर्भिन्नाख्ये जिन्ने सुरमहासुराः ब्रह्माणी मन्त्रभूतेन तोयेनान्ये निराकृताः माहेश्वरी त्रिशूलेन भिन्नाप्ये दुस्तदा परे वाराहीनुण्डघातेन केचिच्चूर्णे कृता भुवि खण्डं खण्डञ्च चक्रेण वैष्णव्या दानवा कृताः वज्रेण चैन्द्री हस्ताग्रा विमुक्तेन तथा परे केचिद्विनेशुरसुरा केचिन्नष्टा महावाद भक्षिताच्चा परे काली शिवदूती मृगाधिपैः श्रीमार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये नमः जगदम्बार्पणमस्तु ओम नमः शिवाय ओम ऋषुर्वाच शुम्भन्यतं दृष्ट्वा भ्रातरं प्राणसंविदम् हन्यमारं बलञ्जैव शुम्भः क्रुद्धो ब्रवीद्वचः बलावले पदुष्टे त्वं मातुर्गे गर्वमावह अन्यासां बलमाश्रित्य युज्यते जाजमानिनी देव्युवाच एकैवाहं जगत्यत्र द्वितीया काममापरा पश्यैला दुष्टमय्येव विशन्त्यो मद्विभूतयः ततः समस्तास्ता देव्यो ब्रह्माणि प्रमुखालयम् तस्या देव्या तनो जग्भोरेकैवासेत्तदाम्बिका देव्युवाच अहं विभूत्या बहुभिरिहरूपैर्यदाक्षदा तत्संवृतं मयैकैवधिष्ठाम्याजौ स्थिरो भव ऋषिरुवाच ततः प्रववृते युद्धं देव्या शुम्भसिजोभयोः पश्यतामेव नामसुराणां च दारुणम् शरवर्णैर्दैजत्रैः सदा जात्रैः सुदारुणैः तयोर्युद्धमभूद्भूयः सर्वलोकभयङ्करम् दिव्यान्यस्त्राणि शतजो मूचेयान्यताम्बिका भवञ्जदानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन शास्त्राणि दिव्यानि परमेश्वरी भवञ्जलीलयैवो ग्रहुङ्गारोच्चारणादिभिः ततः शरशतैर्देवीमाच्छादयतसोऽसुरः सापि तत्कुपिता देवी धनुश्चिच्छेदचेषुभिः चिन्ये धनुषि दैत्येन्द्रस्तदा शक्तिमतारदे चिच्छेदेवी चक्रेण तामप्यस्य करे स्थिताम् ततः खड्गमुपादाय शतचन्द्रं च भानुमत अभ्यदावरदान् देवीं दैत्यानामधिपेश्वरः तस्या परदेवाशु खड्गं चिच्छेदचण्डिका धनुर्मुक्तैः शतैर्बाणैः चर्मचार्गकरामलम् अश्वांशपातयामास रथं सारथिना सह हताश्वत्सरदा दैत्यश्चिन्नधन्वा विसारथिः जग्राहमुद्गरं घोरमम्बिका निधनोद्यतः चिच्छेदावदस्तस्यामुद्गरं निशितैः शरैः तथापि सोऽप्यदावत्ता मुष्टिमुद्यम्य वेगवान् समुष्टिं पातयामास हृदये दैत्यपुङ्गवः देव्यास्त्रञ्जापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपातमहीतले स दैत्यराजः सहसा पुनरेव ततोत्थितः उत्पत्य च प्रगृह्योच्चैर्देवीङ्गगणमाश्रितः तत्रापि सा निराधारायुधे तेन चण्डिका नियुद्धङ्गे दैत्यश्चण्डिका च परस्परम् चक्रतो प्रथमौ सिद्धमुनिविस्मयकारकम् ततो नियुद्धौ सुचिरं कृत्वा तेनाम्बिका सह उत्पाट्य भ्रामयामास चिक्षेप धरणीतले सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगवान् अभ्यदावरदुष्टात्मा चण्डिका निधनेच्छया तमायान्तन्दतो देवी सर्वदैत्यजनेश्वरम् जगत्यां पातयामास भित्त्वा शूलेन वक्षसि सकदासोपपातोर्व्यां देवी शूलाग्रवीक्षतः चारयन् सकलां पृथ्वीं साब्धिद्वीपां समर्वताम् ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगत्स्वास्थ्यमतीवापनिर्मलं च भवन्नभः उत्पादमेघाः शोल्काये प्रागासंस्ते शमय्ययुः सरितो मार्गवाहिन्यस्तदा संस्तत्र बाधिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूवुर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयं तदैवान्येन दुश्चाप्सरो गणाः पुण्यस्ततावादा सुप्रभो भूद्दिवाकरः
स्वस्ति श्री सूर्यसावर्णिके पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये दशमः जगदम्बार्पणमस्तु। ॐ ऋषिरुवाच देव्याः ते तत्र महासुरेन्द्रे पुरोगवास्ताम् कात्यायनी दुष्टमुनिष्ठलाभात्विकाशवक्राव्यविकासदाशाः देवी प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवी चराचरस्य आधारभूता जगतस्त्वमेका महीश्वरूपेण यतश्चिदासि अपां स्वरूपश्च जयात्मयै ददाप्यायने कृष्णमलङ्घ्यवीर्ये त्वं वैष्णवी शक्तिरनन्तवीर्या विश्वस्य बीजम् परमाशिवाया सम्मोहितम् देवि समस्तमेतत्त्वं वै प्रसन्ना भुविमुक्तिहेतुः विद्या समस्ता सर्वदेवि भेदा श्रियः समस्ताः सकला जगत्सु वयैकया पूर्जमम् मयै तत्काते स्तुतिस्तव्य परापरोक्तिः सर्वभूतायदा देवी मुक्तिमुक्तिप्रदायिनी त्वं सुधा सुतयेका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि स्थिते स्वर्गापवर्गदे देवी नारायणि नमोऽस्तुते कलाकाष्ठादिरूपेण परिणामप्रदायिनी विश्वस्योपरदौ शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमये नारायणि नमोऽस्तुते शरणागतीनार्थपरित्राणपरायणे सर्वस्यार्तिहरे देवि नारायणि नमोऽस्तुते हंसयुक्तविमानस्थे ब्रह्माणि रूपधारिणि कौशाम्भाक्षरिके देवि नारायणि नमोऽस्तुते त्रिशूलचन्द्राहिधरे महावृषभवाहिनी माहेश्वरी स्वरूपेण नारायणि नमोऽस्तुते महाशक्तिधरे नघे कौमारी रूप संस्थाने नारायणि नमोऽस्तुते शङ्खचक्रगदाचारङ्गग्रीड परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते गृहीतोऽग्रमहाचक्रे दौष्ट्रोद्धृतवसुन्धरे वराहरूपिणि शिवे नारायणि नमोऽस्तुते नृसिंहरूपेणोग्रेणान्दोदयित्यान् कृतोद्यमे त्रैलोक्यत्राणसहिते नारायणि नमोऽस्तुते किरीटिनि महावज्रे सहस्रनयनोज्ज्वले वृत्रप्राणहरे जयेन्द्रि नारायणि नमोऽस्तुते शिवदूतीस्वरूपेण हतदैत्यमहाबले घोररूपे महारावे नारायणि नमोऽस्तुते दंष्ट्राकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते लक्ष्मीलज्जे महाविद्ये श्रद्धे पुष्ट्यस्वदे ध्रुवे महारात्रि महामाये नारायणि नमोऽस्तुते मेधे सरस्वति वरे भूतिभाभ्रविदामसि नियते त्वं प्रसीदेशे नारायणि नमोऽस्तुते सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते वयेभ्यस्त्राहिनो देवि दुर्गे देवि नमोऽस्तुते हे दत्ते वदनं सौम्यल्लोचनत्रयभूषितम् पातु नः सर्वभूतेभ्यः कात्यायनि नमोऽस्तुते ज्वालाकरालमत्युग्रमशेषासुरसूदनम् त्रिशूलम् पातु नो भीतेर्भद्रकालि नमोऽस्तुते हिनश्चैत्यदेशांसिस्वरेण पूर्यया जगत् सा घण्टा पातु नो देवि पापेभ्यो नः सुदानि वा असुरासृग्वसा पङ्कजर्जितस्ते करोज्ज्वलः शुभाय खड्गो भवतु चण्डिके त्वान्नता वयम् रोगानशेषानपहंसि दुष्टारुष्टादुकामान् सकलानभीष्टान् त्वामाश्रितानान्न विबन्धराणान् त्वामाश्रितायाग्रयताम् प्रयान्ति ये तत्कृतं यत्कथनन्वयाद्यधर्मद्विषान् देवि महासुराणाम् रूपैर्नेकैर्भूतात्ममूर्तिम् कृत्वा अम्बिके तत्प्रकान्या विद्यासु शास्त्रेषु विवेकदीपेष्वाद्येषु वाक्येषु जगात्वदन्या मम त्वगर्देवि महान्धकारे विभ्रामयत्ये तदेव विश्वम् रक्षांसि यत्रोऽग्रविराश्च नागा यत्रादयोदस्यु बलानि यत्र दावानलो यत्र ददाब्धि मध्ये तत्र स्थिता त्वं परिपाहि विश्वम् विश्वेश्वरि त्वं परिपाहि विश्वम् विश्वात्मिका धारयसीह विश्वम् विश्वे च वन्द्या भवती भवन्ति विश्वाश्रयाये त्वयि भक्तिनम्राः देवि प्रसीद परिपालय लोनिभीतेर्नित्यं यथा सुरवधातु तदैव सद्यः पापानि सर्वजगतां प्रथमन्नयाशूत्पादपाकजनितां च मोहोपसर्गान् प्रणदानां प्रसीद त्वं देवि विश्वाद्यहारिणी त्रैलोक्यवासिनामीड्ये लोकानां वरदा भव देव्युवाच वरदाहं सुरगणा वरयन् मनसेच्छताम् तं ऋणध्वं प्रयच्छामि जगतामुपकारकम्
देवाऊचुः सर्वाबाधा प्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैरिविनाशनम् देव्युवाच वैवस्वतेन्दरे प्राप्ते अष्टाविंशतिमे युगे शुम्भोऽनुशुम्भश्चैवान्या उत्पत्स्यते महासुरौ नन्दगोपगृहे जाता यशोदा गर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलनिवासिनी पुनरप्यतिरौद्रेण रूपेण पृथिवीतले अवतीर्यहनिष्यामि वै प्रजितां सुदानवान् भक्षयन्त्याच्युतानुग्रान् वै प्रजितान् महासुरान् रक्तादन्ता भविष्यन्ति दाडिमे कुसुमोपमाः ततो मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तुवन्तो व्याहरिष्यन्ति श्रुतौ रक्तदन्तिकाम् भूयश्च शतवार्षिक्यामनावृष्ट्यामनं मथे मुनिभिः संस्मृता भूमौ सम्भविष्याम्ययोनिजा ततश्च तेन नेत्राणाञ्जीक्षिष्याम्यहं मुनीन् कीर्तयिष्यन्ति मुनुजाः सदाक्षीमिति मान्दतः ततोऽहमखिलं लोकमात्मदेह समुद्भवैः भरिष्यामि सुराशाकैरावृष्टे प्राणधारकैः शाकम्भरे च विख्यातिं ददायास्यामहं भुवि तत्रैव च वदिष्यामि दुर्गमाख्यं महासुरम् दुर्गादेवी विख्यातं तन्मे नाम भविष्यति पुनश्चाहं यदा भीमं रूपं कृत्वा हिमाचले रक्षां विभक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तोष्यन्त्यानम्रमूर्तयः भीमादेवी विख्यातं तन्मे नाम भविष्यति यदा रुणाख्यस्त्रैलोक्ये महाबाधां करिष्यति तदाहं भ्रामरं रूपं कृत्वा सङ्घे षट्पदम् त्रैलोक्यस्य हितार्थाय वदिष्यामि महासुरम् भ्रामरी निजमान् लोकाः सदा स्तोष्यन्ति सर्वतः इत्थं यदा यदा बाधा दानवोत्था भविष्यति तदा तदावतीर्याहं करिष्याम्यति संशयम् स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यसावर्णिके मन्वन्तरे श्रीदेवी माहात्म्ये नारायणी स्तुतिर्नाम एकादशः जगदम्बार्पणमस्तु ॐ नमश्चण्डिकायै ॐ देव्युवाच एभिस्तवैश्च मान्नित्यं स्तोष्यते यः समाहितः तस्याहं सकलां बाधां शमयिष्याम्य संशयम् मधुकैटवनाशं च महिषासुरघातनम् कीर्तयिष्यन्ति एतद्वद्वदं शुम्भनिशुम्भयोः अष्टम्यां च चतुर्दश्यां नवम्यां चैकचेतसः श्रोष्यन्ति चैव ये भक्त्या मम माहात्म्यमुत्तमम् न तेषां दुष्कृतं किञ्चित् दुष्कृतोत्थानजापदः भविष्यति न दारिद्र्यन्न चैवेष्टवियोजनम् शत्रुभ्यो न भयन्तस्य दस्युतो वानराजतः न शस्त्राननुतो यौघात् कदाचित् सम्भविष्यति तस्मान् ममैतन्माहात्म्यं पठितव्यं समाहितैः श्रोतव्यं च सदा भक्त्या परमस्वस्य जनं महत् उपसर्गानजेषां महामारी समुद्भवान् तथा त्रिविधमुत्पादं माहात्म्यं शमयेन्मम यत्र तत्पद्यते सम्यक् नित्यमायतने मम सदा न तद्विमोक्षामि नित्यं तत्र मे स्थितम् बलिप्रदाने पूजायां मध्यकार्ये महोत्सवे सर्वं ममैतन्माहात्म्यमुच्चार्यं श्राव्यमेव च जानता जानता वापि बलिपूजा यदा कृताम् प्रदेशिष्याम्यहं प्रीत्यावन्निहो मन्ददा कृतम् शरत्काले महापूजा क्रियते याजवार्षिकी तस्यां ममैतन्माहात्म्यं श्रुत्वा भक्तिसमन्वितः सर्वाबाधाविनिर्मुक्तो धनधान्यसमन्वितः मनुष्यो मत्प्रसादेन भविष्यति न संशयः श्रुत्वा ममैतन्माहात्म्यं तदा चोत्पत्तयः शुभाः पराक्रमं च युद्धेषु जायते निर्भयः पुमान् रिपवः सङ्घयं यान्ति कल्याणं चोपपद्यते नन्दते च कुलम्बूषां माहात्म्यं मम शृण्वताम् शान्तिकर्मणि सर्वत्र तथा दुःस्वप्नदर्शने ग्रहपीडासु जोग्रासु माहात्म्यं शृणुयान्मम उपसर्गाश्रमय्यान्ति ग्रहपीडाश्च दारुणाः दुःस्वप्नभद्रष्टं सुस्वप्नमुपजायते बालग्रहाभिभूतानां बालानां शान्तिकारकम् सङ्घातभेदे जगणां मैत्रीकरणमुत्तमम् दुर्वृत्तानां शेषाणां बलहानिकरं परं रक्षोभूतपिशाचानां पठनादेवनाशनम् सर्वं ममैतन्माहात्म्यं मम सन्निधिकारकम् पशुपुष्पार्घधूपैश्च गन्धदीपैस्तदोत्तमैः विप्राणां भोजनैरोमये प्रोक्षणीयैर्निजम् अन्यैश्च विविधैर्भोगैः प्रदानैर्वत्सरेण या
प्रीतिर्मे क्रियते सास्मिन् सकृदुच्छरिते श्रुते श्रुतं हरति पापानि तथारोग्यं प्रयच्छति रक्षां करोति भूतेभ्यो जन्मनां कीर्तनं मम युद्धेषु चरितयन्मे दुष्टदैत्यनिबर्हणम् तस्मिन् श्रुते वैरिकृतं भयं वोषा न जायते युष्माभिस्तुतयो याश्च ब्रह्मणिविकृताः ब्रह्मणा जगदा सा सुप्रयच्छन्तु शुभां मतिम् अरण्ये प्रान्तरे वा पितावाग्निपरिवारितः दस्युभिर्वावृतः शून्ये गृहीतो वापि शत्रुभिः सिंहव्याघ्रानुयातो वा वने वा वनहस्तिभिः राज्ञा क्रुद्धेन चाज्ञप्तो वद्यो बन्धगतोऽपि वा आघूर्णितो वा वातेन स्थितः पोते महारणवे पदच्युजापि शत्रुषु सङ्ग्रामे बृहदारुणे सर्वा बाधासु घोरासु वेदनाभ्यर्थितोऽपि वा स्मरन्ममैतच्चरितन्नरो मुच्येत सङ्कटात् मम प्रभावात् सिंहाद्यादस्य वो वैरिणस्तथा दूरादेव पलास्मिते स्मरितश्चरितं मम ऋषिरुवाच इत्युक्त्वा सा भगवती चण्डिका चण्डविक्रमा पश्यतां सर्वदेवानां तत्रैवान्तरधीयत तेऽपि देवानिरातङ्काः स्वाधिकारान्यथा पुरा यज्ञभावुजः सर्वे चक्रुर्विनिहतारयः दैत्याश्च देव्या निहते शुम्भे देवरिपौयुधि जगद्विध्वंसके तस्मिन् महोग्रे तुलविक्रमे निशुम्भे च महावीर्ये शेषाः पादालमाययुः एवं भगवती देवी सा नित्यापि पुनः पुनः सम्भूय गुरुते भूपजगतः परिपालनम् तयैतन्मोह्यते विश्वं सैव विश्वं प्रसूयते सायाजिताज विज्ञानं दुष्टार्थिं प्रयच्छति व्याप्तं तयैतच्छकलं ब्रह्माण्डं मनुजेश्वर महादेव्या महाकाली महामारी स्वरूपया सैव काले महामारी सैव दृष्टिर्भवत्यजा स्थितिं करोति भूतानां सैव काले सनातनी भवकाले नृणां सैव लक्ष्मीर्वृद्धिप्रदा गृहे सैवाभावे तथा लक्ष्मीर्विनाशायोपजायते सुधा सम्भूषिता पुष्पैर्धूप ददाति वित्तं मुद्रांश्च मतिन्दरमेकदेव शुभाम् स्वस्ति श्रीमार्कण्डेयपुराणे सूर्यधावण्यके मन्वन्तरे श्रीदेव्याश्चरितमाहात्म्ये भगवती वाक्यं नाम 12 श्रीजगदम्बार्पणमस्तु। ॐ नमश्चण्डिकायै। ॐ ऋषिरुवाच एतत्ते कथितं भूपदेवी माहात्म्यमुत्तमम् एवं प्रभावा सा देवी येदन्धार्यते जगत् विद्यारथैव क्रियते भगवद्विष्णुमायया तया त्वमेष वैश्यश्च तथैवान्ये विवेकिनः मोह्यन्ते मोहिताश्चैव मोहमेष्यन्ति चापरे तामुपैहि महाराज शरणं परमेश्वरीम् आराधिता सैव नृणां भोगस्वर्गापवर्गदा। मार्कण्डेय उवाच इति तस्य वचः श्रुत्वा पुरतः नराधिपः प्रणिपत्य महाभागन्धवृण्यौ संसदव्रतम् निर्विण्णोतिमवत्वेन राज्यापहरणेन च जगाम सद्यस्तपसे रजवैश्यो महामुने सन्दर्शनार्थमुम्बाया नदी पुलिनमास्थितः स च वैश्यस्तपस्ते देवी सूक्तं बलं जपन् तौ तस्मिन् मुनिने देव्या कृत्वा मूर्तिं महीमयीम् अरणाञ्चकृतुसज्जा पुष्पधूपाग्निदर्पणैः निराहारौ यथात्मानौ तन्मनस्कौ समाहितौ तददुस्तौ बलिञ्जैव निजगात्रासुक्षितम् एवं समाराधयतो त्रिभिर्वर्षैरदात्मनोः परितुष्टा जगद्धात्रे प्रत्यक्षं प्राहचण्डिका देव्युवाच यत्प्रार्थते त्वया भूपत्वया च कुलनन्दन मत्तस्तत्राप्यतां सर्वं परितुष्टारदामि ते। मार्कण्डेय उवाच ततो वपुरे नृपो राज्यमभिभ्रंश्यन्यजन्मनि अत्रैव जनिजं राज्यं हतशत्रुबलं बलात् सोऽपि वैश्यस्ततो ज्ञानं वपुरे निर्विण्णमानसः ममेत्यहमिति प्राज्ञः सङ्गविच्छुतिकारकम्। देव्युवाच स्वल्पैरहोभिर्नृपते स्वं राज्यं प्राप्स्यते भवान् हत्वा रिपूनस्खलितं तव तत्र भविष्यति मृतश्च भूयः सम्प्राप्य जन्मदेवाद्विवस्वतः सावर्णिको मधुर्नाम भवान् भुवि भविष्यति वैश्यवर्यज्ञायज्ञोविवाञ्छितः तं प्रयच्छामि संसिद्ध्यै ज्ञानं भविष्यति। मार्कण्डेय उवाच इति दत्त्वा तयोर्देवी यथा विनटितं वरं बभूवान्तर्हिताद्यो भव्यादाभ्यामविष्टुला एवं देव्या वरं लब्ध्वा दुरदः क्षत्रियर्णवः सूर्याज्जन्मसमासाद्यथा वर्णिर्
इति दत्त्वादयोर्देवी यथा विललितं वरम् बभूवान्तर्हिता सद्योपज्ञाताभ्यामविष्टुता एवं देव्या वरं लब्ध्वा दुरदः क्षत्रियर्णवः सूर्याज्जन्मसमासाद्य सावर्णिर्भविता मनुः क्लीं ॐ श्री मार्कण्डेय पुराणे सूर्यसावर्णिके मन्वन्तरे देवी माहात्म्ये त्रयोदशः जगदम्ब विश्वपालिनी माता की जय पार्वती हर हर महादेव जगत गुरु श्री भारती तीर्थ महाराज की जगत गुरु शंकराचार्य श्री विधुशेखर भारती महास्वामी जी की ओम नमश्चण्डिकायै ओम ऐं मार्कण्डेय उवाच सावर्णिस्वर्यतनयो यो मनः कथ्यतेष्टमः निशामय तदुत्पत्तिं विस्तराद् गदतो मम महामायानुभावेन यथा मन्वन्तराधिपः स बभूव महाभागस्सावर्णिस्तनयोर्वेः स्वारोचिषेन्दरे पूर्वं चैत्रवंशसमुद्भवः सुरथो नाम राजाभूत् समस्ते क्षितिमण्डले तस्य बालय तस्य पुत्राणि पौरुषान् बभूवक्षत्रवा भूपाः कोलाविध्वंसिनस्तदा तस्य दैरभवद्युद्धमतिप्रबलदन्यनः न्यूनैरपि सतैर्युद्धे कोलाविध्वंसभिर्जितः ततः स्वपुरमाजातो निषदेशाधिपभवत् आक्रान्तस्य महाभागस्तैस्तदा प्रबलार्भिः अमात्यैर्बलिभिर्दुष्टैर्दुर्बलस्य दुरात्मभिः कोशाबलन्दा परदं तत्रापि स्वपरे ततः ततो मृगया व्याजेन हृतस्वाम्यस्य भूपतिः एकाकी हयमारुह्य जगामगहनं वनं स तत्राश्रममद्राक्षे द्विजवर्यस्य मेधसः प्रशान्तश्वापदाकीर्णं मनुष्यशापशापितं तस्थो कञ्चित्सकालं च मुनिनाथेन सत्कृतः इतश्चेदश्च वितरंस्तस्मिन् मुनिवराश्रमे सोचिन्तयत्तदा तत्र ममत्वा कृष्टमानसः मत्पूर्वैः पालितं पूर्वं मया हीनं पुनः हि तदा मद्वृत्तैस्तैर्धर्मतः पाल्यते न वा न जाने स प्रधानो मे शूरो हस्ते सदा मदः मम वैरवशंयातः कान् भोगानुपलप्स्यते ये ममानुगता नित्यं प्रसादधनभोजनैः अनुवृत्तिं ध्रुवन्तेऽद्य कुर्वन्त्यन्यमहे भृताम् असम्यग्वयशीलैस्तैः कुर्वद्भ्यः सततं ययम् सञ्जतः स्वात दुःखेन क्षयं कोशो गमिष्यते एतच्चान्यच्च सततं चिन्तयामास पार्थिवः तत्र विप्राश्रमाभ्यासे वैश्यमेकं ददर्शसः सपृष्टस्तेन कस्त्वं भो हेतुश्चागमनेत्रकः सशोकैव कस्मात् बन्धुरमणा इव लक्षसे इत्याकर्णिमजस्तस्य भूपतेः प्रणयोदितं प्रत्यवाच सतं वैश्यः प्रश्रयामनतो नृपं वैश्य उवाच समाधरणाम वैश्योऽहमुत्पन्नो धनिनाङ्कुले पुत्रदारेण रस्तश्च धनलोभादसाधुभिः विहीनश्च धनैर्दारैः पुत्रैरादाय मे धनं वनमभ्यागतो दुःखेन रस्तश्चात्तबन्धुभिः सोऽहन्न वेद्मि पुत्राणां कुशला कुशलात्मिकां प्रवृत्तिं सजनानां च दाराणां चात्रसंस्थितः किन्नु तेषां गृहे क्षेमम क्षेमं किन्नु साम्प्रतं कथं ते किन्नु सद्वृत्ता दुर्वृत्ताः किन्नु मे सुताः राजोवाच यैर्निरस्तो भवान् लुब्धैः पुत्रदारादिभिर्धनैः तेषु किं भवतः स्नेहमनुबध्नाति मानसं वैश्य उवाच एवमेतद्यथा प्राह भवानस्मद्गतं वचः किं करोमि न बध्नाति मम निष्ठुरतां मनः यैः सन्त्यज्य पितृस्नेहं धनलुब्धैर्निराकृतः पतिस्वजनहार्दं च हार्दितेष्वेव मे मनः किमेतन्नाभिजानामि जानन्नपि महामते यत्रेम प्रवणं चित्तं विगुणेष्वपि बन्धुषु तेषां कृते मे निःश्वासो दौर्मणस्यञ्च जायते करोमि किं यन्न मनस्तेष्वप्रीतिषु निष्ठुरम् मार्कण्डेय उवाच ततस्तौ सहितो विप्रदं मुनिं समुपस्थितो समाधिर्नाम वैश्यौ सोदरपार्थिवदत्तमः कृत्वा ददौ यथा न्यायं यथार्हं तेन संविदम् उपविष्टौ कथाः काश्चिच्चक्रुधुर्वैश्यपार्थिवो राजोवाच भगवन् स्वामहं भ्रष्टुमिच्छाम्येकं वदस्व तत् दुःखाय जन्मे मनसः स्वचित्तायत्तदां विना मम त्वं गतराज्यस्य राज्याङ्गेष्वखिलेष्वपि जानतोऽपि यथाज्ञस्य किमेतन्मुनिसत्तमा अयं च निकृतः पुत्रैर्दारैर्भृत्यैस्ततोज्जितः स्वजनेन च सञ्जक्तस्ते तथाप्यति एवमेष तथाहं जद्वावप्यत्यन्त दुःखितो दृष्टदोषे विषये ममत्वा कृष्टमानसौ तत्किमेतन्महाभागयन्मोहाज्ञानिनोरपि ममास्य भवत्येषा विवेकान्धस्य मूढता ऋषिरुवाच ज्ञानमस्ति समस्तस्य जन्तोर्विषयगोचरे विषयाश्च महाभागयान्तरे पृथक् पृथक् दिवान्धाः प्राणिनः केचिद्रात्रावन्
प्रसन्धास्तथा परे केचिद्दिवा तथा रात्रौ प्राणिनस्तुल्यदृष्टयः ज्ञानिनामनुजाः सत्यं किन्नुते न हि केवलम् यतो हि ज्ञानिनः सर्वे पशुपक्षिमृगादयः ज्ञानं च तन्मनुष्याणां यत्तेषां मृगपक्षिणां मनुष्याणां च यत्तेषां तुल्यमन्यत्तथोभयोः ज्ञाने पश्यति पश्येतान् पतङ्गान् चावचञ्चुषो कणमोक्षादृतान् मोहात् पीड्यमानानपेक्षुता मानुषामनुजव्याग्रसाभिलाषाः सुतान् प्रति लोभात् प्रत्युपकाराय नन्वेदान् किन्न पश्यति तथापि ममता वर्ते मोहकर्ते निपातिताः महामाया प्रभावेण संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो योगनिद्रार्गत्पतेः महामाया हरेश्चैषा दया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि देवे भगवते भगवते सा बलादाकृष्य मोहाय महामाया प्रयच्छति तया विसृज्यते विश्वं जगते चराचरम् सैषा प्रसन्ना वरदा नृणां भवति मुक्तये सा विद्या परमा मुक्तेर्हेतुभूता सनातनी संसारबन्धहेतुश्च सैव सर्वेश्वरेश्वरी राजोवाच भगवन् काहि सा देवी महामायेति यां भवान् ब्रवीति कथमत्मन्ना सा कर्मास्याश्च किन्विज यत्प्रभावा च सा देवी यत्स्वरूपा च तद्भवा तत्सर्वं श्रोतुमिच्छामि त्वत्त्वा ब्रह्मविदां वर ऋषिरुवाच नित्येव सा जगन्मूर्तिस्तया सर्वमिदं ततम् तथापि तत्समुत्पत्तिर्बहुधा श्रूयतां मम देवानां कार्यसिद्धिर्दमाभिर्भवति सा यदा उत्पन्नेति तदा लोकेषा नित्या